ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்றைய வைசாக சுக்லபக்ஷ திருத்தியை திதியான அக்ஷய திருத்தியை தினத்தில் நாம் செய்யும் நற்செயல்கள் எல்லாம் பல ஆயிரம் மடங்கு நற்பலனை அள்ளி தரும் என்று பவிஷ்யோத்திர புராணம் சொல்கிறது இந்த தினத்தில்தான் குபேரன் சங்கநிதி பத்மநிதி என்ற நிதி கலசங்களை பெற்ற செல்வத்திற்கு அதிபதியான குபேரரும் இந்த அக்ஷய திருத்தியை தினத்தில் அன்னை மகாலட்சுமியை வணங்குவதாக லட்சுமி தந்திரம் என்ற நூல் சொல்கிறது அதனால் இந்த தினத்தில் குபேர லட்சுமி பூஜை செய்வது மிக விசேஷமாக கருத து இது லட்சுமி கட்டாக்சத்தை ஒருவருக்கு கொடுக்கும் பூஜை செய்வோர் செய்யாதோர் என அனைவரும் பயன்பெற வேண்டிய இந்த நன்னாளில் நாம் இந்த குபேர சம்பத்தை பாராயணம் செய்யலாம் அன்னம் அளிக்கக்கூடியவர் அன்னபூரணி காசியில் அன்னபூர்ணி தாயாரிடமிருந்து சிவபெருமான் தமது பிக்ஷை பாத்திரம் நிரம்பும் அளவு உணவை பெற்றதும் ஒரு அக்ஷயத்தே தினத்திலே இது அன்னபூர்ணி ஜெயந்தியாகவும் கொண்டாடப்படுகிறது இந்த தினத்தில் அன்னதானம் செய்வது உயரிய பலன் தரும் நாம் ஆதிசங்கரர் அருளிய ஸ்ரீ அன்ன வராது பாராயணம் செய்யலாம் அது மட்டுமல்லாமல் அனைவருக்கும் அனைத்தும் குறைவில்லாமல் நிறைவாக அக்ஷயமாக இருக்க வழிவகுக்கும் என்றும் சொல்லப்படுகிறது நாம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ மகாலட்சுமி ஸ்தோத்திரம் இந்திர கிருத்தம் உவாச்ச नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वादात्र्यै नमो नमः हरिभक्तिप्रदा त्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपत्न्यै च शोभते सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेय महालक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीनृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिस्सागरे याता दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वम् कमला कमलालया स्वाहा त्वं च हविर्दानि कव्यदानि स्वदा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारावसुन्दरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोध च वरदा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत् सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा मातास्तनन्दानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतक मातृहीनस्तनान्तस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मा भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहम् यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानम् देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सम प्रणनामसाश्रुनेत्रो मूर्ना चैव पुनःपुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारम् सुरार्ते च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरम् केशवाय ददौ लक्ष्मीः सन्तुष्टा सुरसंसदि ययुर्देवाश्च सन्तुष्टाः स्वस्वं च नारद देवी ययौ हरिस्थानम् दृष्टा क्षीरोदशायिनः ययतुश्चैव स्वगृहम् ब्रह्मेशाणौ च नारद दत्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्दृणां सिद्धस्तोत्रं यदि पटेन् मासमेकं तु सन्ततं महासुखी च राजेन्द्रो भविष्यति न संशयः इति श्रीमहालक्ष्मीस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः श्री आदिशङ्कर विरचित श्री, श्री, श्री अन्नपूर्णा स्तोत्रं श्री अन्नपूर्णाष्टकम् नित्यानन्दकरि वराबयकरि सौन्दर्य निर्दूता किल घोरपावनकरि प्रत्यक्ष माहेश्वरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि नित्यानन्दकरि सौन्दर्य रत्नकरि निर्दूता किल घोरपावनकरि प्रत्यक्ष माघेश्वरि प्राळेयाचलवंश भिक्षां देहि कृपावलम्बन करि नानारत्नविचित्रभूषणकरी नाना मुक्ताहारविलम् Baमा nevil las <laughs> वक्षो जम्भान्तरि काश्मीरागरुवासिता रुचिकरि काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि योगानन्दकरी रिपुक्षयकरी धर्मार्थनिष्ठाकरी धर्मार्तनिष्ठाकरि त्रैलोक्यरक्षाकरी सर्वैश्वर्य स्त वाञ्छितकरि भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि कैलासाचलकन्दरालय करि गौरी उमाशङ्करि कौमारि निगमार्त गोचर ओङ्कार बीजाक्षरि मोक्षद्वारकपाठपाठन करि काशी देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि दृश्यादृश्य विभूतिवाहन ब्रह्माण्ड भाण्डोदरी लीला नाटकसूत्रभेदन करि विज्ञानदीपाङ्कुरी श्रीविश्वेशमनः प्रसादन करि काशीपुरादीश्वरि भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि उर्वी सर्वजनेश्वरी भगवति मातान्नपूर्णेश्वरि वेणीनी मान कुन्तल दरि नित्याी साक्षान् मोक्षकरि सदा शुभकरि काशी भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि आ दिक्षान्त समस्तवर्णन करि शम्भोस्त्रि नित्याङ्कुरा शर्वरी स्वर्गद्वार कवाटपाटन भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि देवी सर्वविचित्र न रचित दाक्षायणे वामे स्वादुपयोदरा प्रियकरी सौभाग्यमाहेश्वरि भक्ताभीष्टकरि सदा शुभकरी काशी पुरादीश्वरि भिक्षां देहि कृपावलम्बन करि चन्द्रार्कानलकोटिकोटिसदृशा नल कोटि चन्द्रार्कवर्णेश्वरी सदृशा चन्द्रां माला पुस्तकपाश साङ्कुश भिक्षां देहि कृपावलम्बन करि क्षत्रत्राणकरी महाभयकरि माता कृपासागरी सर्वानन्दकरि सदाशिवकरी विश्वेश्वरी श्रीधरि दक्षाक्रन्दकरी निरामयकरी निरामय भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि अन्नपूर्णे सदा पूर्णे शङ् करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिव श्च स्वदेशो भुवनत्रयम् इति श्रीशङ्कर भगवतः कृतौ श्री अन्नपूर्णा स्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः